नमः सर्वेभ्यः सुप्रभातञ्च। अथ भारतीये नाट्यशास्त्रे छन्दोवृत्तविधिः नाम 15 अध्यायं शृणुमः। छन्दांस्येवं हि यानीह मयोक्तानि द्विजोत्तमाः वृत्तानि तेषु नाट्येऽस्मिन् प्रयोज्यानि निबोधत। आद्ये पुनरन्ध्ये द्वे द्वे गुरुणी चेत् सा स्यात्तनुमध्या गायत्रसमुत्था सन्त्यक्तविभूषा भ्रष्टाञ्जननेत्रा हस्तार्पितगण्डा किं त्वं तनुमध्या। लघुगण आदौ भवति चतुष्कः गुरुयुगमन्ते मकरकशीर्षा। स्वयमुपयान्तं भजसि न कान्तं वरतनु किं त्वं मकरकशीर्षा। एकमात्रं षट्के स्यात् द्वितीयं पादे ख्यातरूपा वृत्ते मालिनी सा नाम्ना। स्नानगन्धस्रग्भिर्वस्त्रभूषायोगैः व्यक्तमेवैषा त्वं मालिनी प्रख्याता। द्वितीयं पञ्चमं चैव लघु यत्र प्रतिष्ठितं शेषाणि च गुरूणि स्युर्मालती नाम सा यथा। शोभते बद्धया षट्पदा विद्धया मालती मालया मानिनी लीलया। द्वितीयं च चतुर्थं च पञ्चमं च यदा लघु यस्या सप्ताक्षरी पादे साज्ञेया तुद्धता यथा। दन्तकुन्दकृताङ्गं व्याकुलालकशोभं शंसतीव तवास्यं ह्युद्धतं रतयुद्धम्। आदौ द्विनिधने चैव गुरुणी यत्र वै तदा पादे सप्ताक्षरे ज्ञेया नाम्ना भ्रमरमालिका। नानाकुसुमचित्रे प्राप्ते सुरभिमासे एषा भ्रमतिमत्ता कान्ते भ्रमरमाला। आद्यं तृतीयमन्त्यं च पञ्चमं सप्तमं तथा गुरुण्यष्टाक्षरे पादे सिंहलीलेति सा स्मृता। यत्त्वया ह्यनेकभावैश्चेष्टितं रहस्सुगात्री तन्मनो मम प्रविष्टं वृत्तमत्र सिंहलीलम्। चतुर्थं च द्वितीयं च षष्ठमष्टममेव च गुरूण्यष्टाक्षरे पादे यत्र तन्मत्तचेष्टितं मदावघूर्णिते क्षणं विलम्बिताकुलालकम् असंस्थितैः पदैः प्रिया करोति मत्तचेष्टितम्। अष्टाक्षरकृते पादे सर्वाण्येव भवन्ति हि गुरूणि यस्मिन् सा नाम्ना विद्युन्मालेति कीर्तिता। साम्भोभारैरानर्दद्भिः श्यामाम्भोदैर्व्याप्ते व्योम्नि आदित्यांशुस्पर्धिन्येषा दिक्षु भ्रान्ता विद्युन्माला। पञ्चमं सप्तमं चान्द्यं गुरुपादेष्टके तथा छन्दोज्ञैर्ज्ञेयमेतत्तु वृत्तं चित्तविलासितं। स्मितवशविप्रकाशैर्दशनपदैरमीभिः वरतनुपूर्णचन्द्रं तव मुखमावृणोति। नवाक्षरकृते पादे त्रीणि स्युर्नैध
धनानि तु गुरूणि यस्या सा नाम्ना ज्ञेया मधुकरी यथा कुसुमितमभिपश्यन्ति विविधतरुगणैश्चन्नं वनमतिशयगन्धाढ्यं भूमतिमधुकरी हृष्टा दशाक्षरकृते पादे त्रीण्यादौ त्रीणि नैधने यस्या गुरूणि सा ज्ञेया पङ्क्तिरुत्पलमालिका अस्मिंस्ते भ्रमरनिभे कान्ते नानारत्नरचितभूषाढ्ये शोभामावहति शुभां मूर्ध्नि प्रोत्फुल्लाकुवलयमालेयम् द्वितीय चतुर्थं च षष्ठमष्टममेव च ह्रस्वं दशाक्षरे पादे यत्र सा शिखिसारिणी नैव तेस्ति सङ्गमो मनुष्यैर्नाभिकामभोगचिह्नमन्यन् गर्भिणीव दृश्यसे ह्यनार्ये किं मयूरसारिणी त्वमेवम् आद्यं चतुर्थमन्त्यं च सप्तमं दशमं तथा गुरूणि त्रैष्टुभे पादे यत्र स्युर्दोधकं तु तत् प्रस्खलिताग्रपदप्रविचारं मत्तविघूर्णितगात्रविलासं पश्य विलासिनि कुञ्जरमेतं दोधकवृत्तगतिं प्रकरोति आदौ द्वे पञ्चमं चैवापृष्टमं नैधनं तथा गरूण्येकादशे पादे यत्र तन्मोदकं यथा एषो बुधनिस्वनतुल्यरवः क्षीबस्खलमानविलम्बगति श्रुत्वा घनगर्जितमद्रितटे वृक्षान् प्रतिमोदयति द्विरतः नवमं सप्तमं षष्ठं तृतीयं च भवेल्लघु एकादशाक्षरे पाद इन्द्रवज्रेति सा यथा त्वं दुर्निरीक्ष्या दुरतिप्रसादा दुःखैकसाध्या कठिनैकभावा सर्वास्वस्थासु च कामतन्त्रे योग्यासि किं वा बहुनेन्द्रवज्रे एभिरेव तु संयुक्ता लघुभिस्त्रैष्टुभियता उपेन्द्रवज्रा विज्ञेया लघ्वादाविह केवलं प्रिये श्रिया वर्णविशेषणेन स्मितेन कान्त्या सुकुमारभावात् अमीगुणारूपगुणानुरूपं भवन्ति ते किं त्वमुपेन्द्रवज्रा आद्यं तृतीयमन्त्यं च सप्तमं नवमं तथा गुरूण्येकादशे पादे यत्र सा तुरथोद्धता किं त्वया सुभटवर्जितात्मना नात्मनो न सुहृदां प्रियं कृतं यत्पलायनपरायणस्य ते याति धूलिरधुनारथोद्धता आद्यं तृतीयमन्त्यं च सप्तमं दशमं गुरु यस्यास्तु त्रैष्टुभे पादे विज्ञेया स्वागता हि सा अद्य मे सफलमायत नेत्रे जीवितं मदन संश्रितभावम् आगतासि भवनं मम यस्मात् स्वागतं तव वरोरुनिषीद षष्ठं च नवमं चैव लघुनी त्रैष्टुभे यदि गुरूण्यन्यानि पादेषु
साज्ञेया शालिनी यथा शीलभ्रष्टे निर्गुणे पापके वा लोके धैर्यादप्रियं न ब्रवीषि तस्मात् शीलं साध्विहेतेनुवृत्तं माधुर्याढ्या सर्वदा शालिनी त्वम् तृतीयं चैव षष्ठं च नवमं द्वादशं तथा गुरूणि जागते पादे यत्र तत्तोडगं भवेत् किमिदं कपटाश्रयदुर्विषहं बहुशाठ्यमधोल्बणरूक्षकथं स्वजनप्रियसज्जनभेदकरं ननु तोडगवृत्तमिदं कुरुषे आद्यं तृतीयमन्त्यं च पञ्चमं षष्ठमेव च तथोपान्त्यं जगत्यां च गुरुचेत्कुमुदप्रभा मन्मथेन वित्थासलिलितभावा नृत्तगीतयोगा प्रविकसिताक्षी निन्द्यमद्य किं त्वं विगलितशोभा चन्द्रपादयुक्ता कुमुदवती च द्वादशाक्षरके पादे सप्तमं दशमं लघु आदौ पञ्चाक्षरी चेदिश्चन्द्रलेखा तु सा यथा वक्त्रं सौम्यं ते पद्मपत्रायताक्षं कामस्यावासं सुभ्रुनोच्चप्रहासं कामस्याबीदं काममाहर्तु कामं कान्ते कान्त्या त्वं चन्द्रलेखेव भासि तृतीयमन्त्यं नवमं पञ्चमं च यदा गुरु द्वादशाक्षरके पादे यत्र सा प्रमिताक्षरा स्मितभाषिणी ह्यचपला पुरुषा निभृतापवादसुमुखी सततम् अभिकस्यचित् युवतिरस्ति सुखा प्रमिताक्षरा स हि पुमान् जयति द्वितीयमन्त्यं दशमं चतुर्थं पञ्चमाष्टमे गुरूणि द्वादशे पादे वंशस्था जगति तु सा न मे प्रिया त्वं बहुमानवर्जितैः कृता प्रिया तैः परुषादिभाषणैः तथा च पश्याम्यहमद्य विग्रहं ध्रुवं न वंशस्थगतिं करिष्यसि चतुर्थमन्त्यं दशमं सप्तमं च यदा गुरु भवेद्धि जागते पादे तदा स्याद्धरिणः प्लुता परुषवाक्यकषाभिहता त्वया भयविलोकनपार्श्वनिरीक्षणा वरतनुः प्रततप्लुतसर्पणैतनुकरोति गतैर्हरिणः प्लुतम् सप्तमं नवमं चान्द्यमुपान्त्यं च यदा गुरु द्वादशाक्षरके पादे कामदत्तेति सा स्मृता करजपदविभूषिता यथा त्वं सुदतिदशनविक्षताधरा च गतिरपि चरणावलग्नमन्दा त्वमसि मृगनिभाक्षि कामदत्ता आद्यं चतुर्थं दशमं सप्तमं च यथा लघु पादे तु जागते यस्या अप्रमेया तु सा यथा न ते काचिदन्या समादृश्यते स्त्री नृलोके विशिष्ट गुणैरद्वितीयैः त्रिलोक्यां गुणाग्र्यान् समाहृत्य सर्वान् जगत्यप्रमेयासि सृष्टा विधात्रा द्वितीयं पञ्चमं चैव हृष्टमैकादशे तथा
पादे यत्र लघूनि स्युः पद्मिनी नाम सा यथा देहतो याशया वक्त्रपद्मोज्ज्वला नेत्रभृङ्गाकुला दन्तहंसैस्थिता केशपाशच्छदा चक्रवाकस्तनि पद्मिनीव प्रिये भासि मे सर्वदा आदौ षड्दशमं चैव पादे यत्र लघून्यथा शेषाणि तु गुरूणि स्युर्जगते पडुसज्ञिता उपवनसलिलानां बालपद्मैर्भ्रमरपरभृतानां कण्ठनादैः मदनमदविलासे कामिनीनां कथयति पडुवृत्तं पुष्पमासः द्वितीयान्त्ये चतुर्थं च नवमीकादशी गुरु विच्छेदोति जगत्यां तु चतुर्भिः सा प्रभावती कथं कमलविशाललोचने गृहं खनि पिहितकरे निशाकरे अचिन्तयन्त्यभिनववर्षविद्युतस्त्वमागता सुतनु यथा प्रभावती त्रीण्यादावष्टमं चैव दशमं नैधनद्वयं गुरूण्यति जगत्यां तु त्रिदिश्चेदैः प्रहर्षिणी भावस्थैर्मधुरकलैः सुभाषितैस्त्वं साडोपस्खलितविलम्बितैर्गतैश्च शोभाढ्यैर्हरसि मनांसि कामुकानां सुव्यक्तं ह्यति जगति प्रहर्षिणी त्वं षष्ठं च सप्तमं चैव दशमेकादशी लघु तयोर्दशाक्षरे पादे ज्ञेयं मत्तमयूरकम् विद्युन्नद्धाहस्येन्द्रधनुरञ्जितदेहा वादोद्धूता श्वेतवलाकाकृतशोभा एते मेघा गर्जितनादोज्ज्वलचिह्ना प्रावृत्कालं मत्तमयूरं कथयन्ति आदौ द्वे च चतुर्थं चापृष्टमेकादशे गुरु अन्त्योपान्त्ये च शक्वर्यां वसन्ततिलका यथा चित्रैर्वसन्तकुसुमीकृतकेशहस्ता स्रग्धाममाल्यरजना सुविभूषिताङ्गी नागावतंसगविभूषितकर्णपाळी साक्षाद्वसन्ततिलकेव विभाति नारी पञ्चादौ शक्वरी पादे गुरूणि त्रीणि नैधने पञ्चाक्षरादौ च यति च असम्बाधा सा स्मृता मानीलोकज्ञश्रुतबलकुलशीलाढ्यो यस्मिन् सम्मानं न सदृशमनुपश्येद्धि गच्छेत्तं त्यक्त्वा द्रुतगतिरपरं देशं कीर्णानानार्थैरवनित्ययमसम्बाधा चत्वार्यादौ गुरूणि स्युर्दशमैकादशे तथा अन्त्योपान्त्ये च शक्वर्या पादे तु शरभायथा एषा कान्ता व्रजति ललितं वेपमाना गुल्मैश्चन्नं वनमभिनवै सम्प्रविद्धं हा हा कष्टं किमिदमिति नो वेत्मि मूढो व्यक्तं कान्ते शरभललितं त्वं करोषि आदौ षड्दशमं चैव
लघूनि स्युस्त्रयोदशम् यत्रादिशाक्वरे पादे ज्ञेयानान्दिमुखी तु सा न खलु तव कदाचित् क्रोधताम्रायताक्षं भृगुडिवलितभङ्गं दृष्टपूर्वं मयास्यं किमिह बहुभिरुक्तैर्याममैच्छाहृदिस्था त्वमसि मधुरवाक्या देवि नान्दिमुखीव। आद्यं चतुर्थं षष्ठं च नैधनं च यदा गुरु षोडशाक्षरके पादे गजं विलसितं तु तत् तोयधरः सुधीरघनपडुपडहरवः सर्चकदम्बनीव कुडजकुसुमसुरभिं कन्दलसेन्द्रगोपकरचितमवनितलं वीक्ष्य करोत्यसौ वृषभगज विलसितकम् आद्यात् पराणि पञ्चैव द्वादशं सत्रयोदशम् अन्त्योपान्त्ये च दीर्घाणि प्रवरं ललितं हि तत् नखालीढं गात्रं दशनविहतं चौष्टकाण्डं शिरः पुष्पोन्मिश्रं प्रविलुलितकेशालकान्तं गदिः खिन्ना चैवं वदनमपि सम्भ्रान्तनेत्रम् आहोश्लाघ्यं वृत्तं प्रवरललितं कामचेष्टम् आद्यात् पराणि पञ्चाथ द्वादशं सत्रयोदशम् अन्त्यं सप्तदशे पादे शिखरिण्यां गुरूणि च महानाद्या भोगे पुलिनमिव ते भाति जघनं तथास्यं नेत्राभ्यां भ्रमरसहितं पङ्कजमिव तनुस्पर्शश्चायं सुतनुसुकुमारो न परुषः स्तनाभ्यां तुङ्गाभ्यां शिखरिणि निभासि दयिते यत्र पञ्चलघून्यादौ त्रयोदश चतुर्दशे षोडशैकादशे चैव वृषभं ललितं तु तत् जलदनिनदं श्रुत्वा गर्जन्मदोच्छयदर्पितो विलिखति महीं शृङ्गाक्षेपैर्वृषः प्रतिनद्य च स्वयुवतिवृतो गोष्ठात् गोष्ठं प्रयाति च निर्भयो वृषभललितं चित्रं वृत्तं करोति च शाद्वले चत्वार्यादौ च दशमं गुरु यत्र त्रयोदशं चतुर्दशं तथान्त्यो द्वे चैकादशमतापि च यदा सप्तदशे पादे शेषाणि च लघून्यथ भवन्ति यस्मिन् साज्ञेया श्रीधरा नामतो यथा स्नानैश्चूर्णैः सुखसुरभिर्गण्डलेपैश्च धूपैः पुष्पैश्चान्यैः शिरसि रचितैः वस्त्रयोगैश्च तैस्तैः नानारत्नैः कनकखचितैः अङ्गसंभोगसंस्थैर्व्यक्तं कान्ते कमलनिलया श्रीधरे वातिभासि आद्यं चतुर्थं षष्ठं च दशमं नैधनं गुरु तद्वंशपत्रपतितं दशभिः सप्तभिर्यतिः एष गजोद्रिमस्तकतटे कलभपरिवृतः
क्रीडति वृक्षगुल्मगहने कुसुमभरनते मेघरवं निशम्य मुदितः पवनसमजवः सुन्दरि वंशपत्रपतितं पुनरपि कुरुते द्वितीयमन्द्यं षष्ठं चाप्यष्टमं द्वादशं तथा चतुर्दशं पञ्चदशं पादे सप्तदशाक्षरे भवन्ति यत्र दीर्घाणि शेषाणि च लघून्यथा विलम्बितगतिः सा तु विज्ञेया नामतो यथा विघूर्णितविलोचना पृथुविघूर्णहारा पुनः प्रलम्बरशनाचलत्स्खलितपादमन्दक्रमा न मे प्रियमिदं जनस्य बहुमानरागेण यः मदेन विवशा विलम्बितगतिः कृता त्वं प्रिये पञ्चादौ पञ्चदशकं द्वादशैकादशी गुरु चतुर्दशं तथान्त्ये द्वे चित्रलेखा धृतौ स्मृता नानारत्नाढ्यैर्बहूभिरधिकं भूषणैरङ्गसंस्थैर्नानागन्धाढ्यैर्मदनजननैरङ्गरागैश्च हृद्यैः केशैः स्नानार्द्रैः कुसुमभरितैर्वस्त्ररागैश्च तैस्तैः कान्ते संक्षेपैः किमिह बहुना चित्रलेखेव भासि अन्त्यं सप्तदशं चैव षोडशं च चतुर्दशं त्रयोदशं द्वादशं च षष्ठमष्टममेव च त्रीण्यादौ च गुरूणि स्युत् यस्मिंस्त्वेकोनविंशके पादे लघूनि शेषाणि शार्दूलक्रीडितं तु तत् नानाशस्त्रशदघ्नितोमरहताः प्रभ्रष्टसर्वायुधा निर्भिन्नोदरपादबाहुवदना निर्नाशितात् शत्रवः धैर्योत्साहपराक्रमप्रभृतिभिस्तैस्तैर्विचित्रैर्गुणैर्वृत्तं ते रिपुघाति भाति समरे शार्दूलविक्रीडितम् चत्वार्यादौ च षष्ठं च सप्तमं च चतुर्दशं तथा पञ्चदशं चैव षोडशं नैधनं तथा एतानि तु गुरूणि स्युः शेषाणि तु लघून्यथा पादे यत्र कृतौ ज्ञेया नाम्ना सुवदना तु सा नेत्रे लीलासते कमलदलनिभे भ्रूचापविनते गण्डोष्टं पीनमध्यं समसहितघनाः स्निग्धाश्च दशनाः कर्णावंसप्रलम्बौ चिबुगमपि नतं घोणासुरुचिरा व्यक्तं त्वं मर्त्यलोके वरतनुविहितास्येका सुवदना चत्वार्यादौ तथा षष्ठं सप्तमं च चतुर्दशम् अष्टादशं सप्तदशं तथा पञ्चदशं पुनः अन्त्योपान्त्ये गुरूण्यत्र लघून्यानि सर्वदा एकविंशतिके पादे स्रग्धरा नाम सा यथा चूताशोगारविन्दैः कुरवकतिलकैः
कर्णिकारे शिरीषैः पुन्नागे पारिजातैर्बकुलकुवलैः किंशुकैः सादिमुक्तैः एतैर्नानाप्रकारैर्धिकसुरभिभिर्विप्रकीर्णैश्च तैस्तैर्वासन्तैः पुष्पवृन्दैर्नरवरवसुधा स्रग्धरे वाद्यभाति चतुर्थमाद्यं षष्ठं च दशमं द्वादशं तथा षोडशाष्टादशे चैव नैधनं च गुरूण्यथा द्वाविंशत्यक्षरे पादे शेषाणि तु लघूनि च भवन्ति यत्र तज्ज्ञेयं मद्रगं नामतो यथा उद्यतमेकहस्तचरणं द्वितीयकररेचकं सुविनतं वंशमृदङ्गवाद्यमधुरं विचित्रकरणान्वितं बहुविधं मद्रगमेतदद्य सुभगे विदग्धगतिचेष्टितैः सुललितैर्नृत्यसि विभ्रमाकुलपदम्बरोरुललितक्रियं समरसम् अन्त्यमेकोनविंशं च सप्तमं सत्रयोदशम् एकादशं सप्तदशं पञ्चमं च गुरूण्यथा शेषाणि च लघूनि स्युर्विकृत्याश्चरणे बुधैः वृत्तं तदश्वललितं विज्ञेयं नामतो यथा रथहयनागयौधपुरुषैः सुसङ्कुलमलं बलं समुदितं शरशतशक्तिकुन्दपरिखासि यष्टिविततं बहुप्रहरणं रिपुशतमुक्तशस्त्ररवभीतशङ्कितभटं भयाकुलदिशं कृतमभिवीक्ष्य संयुगमुखे समीपस्थितगुणं त्वयाश्वललितम् खडादावष्टमं चैव ह्येकादश चतुर्दशे विंशं सप्तदशं चैव त्रयोविंशं तथैव च एतानि च लघूनि स्युः शेषाणि च गुरूण्यथा चतुर्विंशाक्षरे पादे मेघमालीति सा यथा पवनबलसमाहृता तीव्रगम्भीरनादावलाकावली मेखला क्षितिधरसदृशोच्चरूपा महानीलधूमाञ्चनाभाम्बुगर्भोद्भवा सुरपतिधनुरुज्ज्वला बद्धकक्ष्यादडिद्योतसन्नाहपट्टोज्ज्वला गगनतलविसारिणी प्रावृषेण्योन्नता मेघमालादिकं शोभते आद्यं चैव चतुर्थं च पञ्चमं षष्ठमेव च नवमं दशमं चैव नैधनं च भवेद्गुरु पञ्चविंशतिके पादे शेषाण्यथ लघूनि च वृत्तज्ञे सा तु विज्ञेया क्रौञ्चपादीति नामतः यः किल दाक्षं विद्रुतसोमं क्रतुवरमच्चमसमपगतकलशं पातितयूपं क्षिप्तचशालं विजयनमस्समिधमपशुकचरुकं कार्मुकमुक्तेनाशुचकारव्यभगतसुरगणपितृगणमिषुणा नित्यमसौ ते दैत्यगणारि प्रदहतु मखमिव रिपुगणमखिलम् अष्टावादो गुरूणि स्युस्तथा चैकोनविंशकम् एकविंशं तथा चैवं चतुर्विंशं स नैधनम् एतानि गुरुसज्ञानि शेषाण्यथ लघूनि च षड्विंशत्यक्षरे पादे
तत् भुजङ्गविजृम्भितं रूपोपेतां देवी सृष्टां समदगजविलसितगतिं निरीक्ष्य तिलोत्तमां प्रादक्षिण्यात् प्राप्तां द्रष्टुं बहुवदनमचलनयनं शिरः कृतवान् हरिः दीर्घं निःश्वस्यान्तर्गूढं स्तनवदनजघनरुचिरां निरीक्ष्य तथा पुनः पृष्ठेन्यस्तं देवेन्द्रेण प्रवरमणिकनकवलयं भुजङ्गविजृम्भितम्। एतानि समवृत्तानि मयोक्तानि द्विजोत्तमाः विषमार्थसमानां तु पुनर्वक्ष्यामि लक्षणम्। इति भारतीये नाट्यशास्त्रे छन्दोवृत्तविधिः नाम 15 अध्याये समवृत्तयः समाप्ताः। धन्यवादः।